नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। वाहनपरिवर्तननियमलङ्घनानि न्यूनीकर्तुं रथ्यसुरक्षायाः कार्यक्षमतार्थं च विदेशराष्ट्राणां समानरीत्या मुद्रा अधिष्ठित वाहनचालक अनुमति संविधानं केन्द्रसर्वकारेण आविष्करोति। रथ्यसुरक्षायाः आविष्यार्थं केन्द्रपरिवहनमन्त्रिणा श्री नितिन गडकरी महोदयेन आहूते सुरक्षासमारोहे एव स्वयम् इत्थं प्रास्तौत्। मुद्रा अधिष्ठित वाहनचालन अनुमति संविधाने एकैकस्मिन् गतागत नियमलङ्घने एकैकां मुद्रां विनष्टां भवेत्। निश्चितपरिधेः उपरि मुद्राः विनष्टाः सन्ति तर्हि वाहनचालन अनुमतिः 6 मासं यावत् स्थगयितुं शक्यते। अनवरतं नियमलङ्घनं कुर्वतां वाहन अनुमतिः स्थिररूपेण निष्कासयितुं शक्यते। प्रतिवर्षं भारतराष्ट्रे 5 लक्षादुपरि वाहनसङ्घर्षणानि सम्भवन्ति। अस्मिंश्च 1.8 लक्षं यावत् जनाः हताश्च सन्ति। हतेषु 18 45 यावत् वयस्काः अन्तर्भवन्ति इति गतागतमन्त्री प्रस्तावयति स्म। सरिगमा सङ्गीतसङ्घस्य अधीने वर्तमानानां 34,100 गानानि उपयोगात् सङ्गीतनिर्देशकं श्री इळयराजा महोदयं विरुद्ध्य दिल्ली सर्वोच्चन्यायालयः सरिगमा सङ्गीतसङ्घेन कृते प्रतिकृत्याधिकव्यवहारे एव दिल्ली सर्वोच्चन्यायालय न्यायाधीशः तुषार राव गसेल एव ईदृशः निर्णयः करोति स्म। आमसोन् म्यूसिक्, जियो सावन्, ऐट्यून् प्रभृतिषु अङ्गीय प्लाट्फार्म् द्वारा सरिगमा सङ्घस्य अधीने वर्तमानानि गानानि अनुज्ञां विना गानप्रसारणं कृतम् इत्येव ईदृशनिर्णये व्यवहारं कर्तुं सरिगमा सङ्गीतसङ्घः निश्चिगाय। 1969 प्रभृति एकोत्तर 2000 यावत् कृतसंविधाद्वारा 34,100 गानानां प्रतिकृत्यधिकारः सरिगमा सङ्घस्य अधीने अस्ति इति समर्पितस्य वादमुखस्य पश्चात्तले एव तेषां कृते अनुकूलनिर्णयः सर्वोच्चन्यायालयः अदात्। धन्यवादः।